सुवाशोचकुम्भं सुधापूर्णकुम्भं प्रसादावलम्बां प्रभुण्यावलम्बां सदस्वेदो बिम्बं सरागोष्ठबिम्बं भजे शारदाम्बा मजस्रं मदम्बा कडाशे दयाद्रां करेज्ञानमुद्रां कलाभिर्विनिद्रां कलाभिः सुभद्रां पुरन्द्रीं विनीन्द्रं पुरस्तुं गभद्रं भजे शारदाम्बा मजस्रं मदम्बां सुशान्तां सुदेहां गृहन्दे खजान्दां रसल्लतागी मनाद्या मनन्तां स्मरता भसान्त सरोचस्थितां तं ताम, भजे शारताम्बा मजस्रं कुरङ्गे तुरङ्गे मृगेन्द्रे गृगेन्द्र मराले मदेपे महर्षेधिरूढा महत्वा नवम्य सदा सा भजे शारदाम्बा मजस्रं मदम्बा चलत्कान्तिभग्निं जगमोहनाङ्गिं मजन्मानसम्भोज सुभ्राण्डभृङ्गिं निजसोस्त्रसङ्गीतनृत्यप्रभाङ्गीं भजे शारदाम्बा मजस्रं मदम्बा भवाम्बो च नेत्रो च सम्पूज्यमानं लसन्मन्दहासप्रभावक्त्रचिन्नां चलच्चलोत्तारताडङ्गकर्णां भजे शारदाम्बा मजस्रं मदम्बा पडेद्यस्तु भक्त्य नरशारदाम्बा भुजङ्गप्रयादं द्युतिं शुद्धचित्ता भवत्तस्य मातुर्य वाणीप्रवाह कविप्रौढवन्द्य सदा चिह्यकात्या